श्रीशैलेशदयापात्रं धीभक्त्यादिगुणार्णवं यतीन्द्रप्रवणं वन्दे रम्यजामातरं मुनिं लक्ष्मीनादसमारम्भां नादयामुनमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्परां यो नित्यमच्युतपदाम्बुजयुग्मरुक्मां व्यामोहतस्तदितराणि तृणाय मेने अस्मद्गुरोर्भगवतोऽस्य दयैकसिन्धोः रामानुजस्य शरणौ शरणं प्रपद्ये। मातापिता युवतयस्तनया विभूतिः सर्वं यदेव नियमेन मदन्वयानाम् आद्यस्य न कुलपतेर्वकुलाभिरामं श्रीमत्तदङ्घ्रियुगलं प्रणमामि मूर्ध्ना भूतं सरश्च महदाह्वय भट्टनाथ श्रीभक्तिसारकुलशेखरयोगिवाहान् भक्ताङ्घ्रिरेणुपरकालयतीन्द्रमिश्रान् श्रीमत्पराङ्कुशमुनिं प्रणतोऽस्मि नित्यं। पितामहस्यापि पितामहाय प्राचेतसा देशफलप्रदाय श्रीभाष्यकारोत्तमदेशिकाय श्रीशैलपूर्णाय नमो नमस्तात्। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। यस्य द्विरदवक्त्राद्या पारिषद्या परस्यतं विघ्नं निघ्नन्ति सततं विश्वक्सेनं तमाश्रये। ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवमुपास्महे। रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीताया पतये नमः। रामं लक्ष्मणपूर्वजं रघुवरं सीतापतिं सुन्दरं काकुत्स्थं करुणार्णवं गुणनिधिं विप्रप्रियं धार्मिकं राजेन्द्रं सत्यसन्धं दशरथतनयं श्यामलं शान्तमूर्तिं वन्दे लोकाभिरामं रघुकुलतिलकं राघवं रावणारिम् आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। गोष्पदीकृतवाराशिं मशकीकृतराक्षसं रामायण महामालारत्नं वन्दे नीलात्मजं मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविताशाखां वन्दे वाल्मीकिकोकिलं। धर्मात्म्या सत्यसन्धश्च रामो दाशरथिर्यदि पौरुषे च प्रतिद्वन्द्वः शरैनं जहिरावणिं तपस्वाध्यायनिरतं तपस्वी वाग्विदाम्बरं नारदं परिपप्रच्छ वाल्मीकिर्मुनिपुङ्गवम् आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमन्यत्नमास्ताय दुःखक्षयकरो भव। एतदाख्यायतः सर्वं हनुमान् मारुतात्मजः भूयः समुपचक्राम वचनं वक्तुमुत्तरं सफलो राघवोद्योगः सुग्रीवस्य सम्भ्रमः शीलमासाद्य सीताया मम च प्रवणं मनः तपसा धारये लोकान् क्रुद्धो वा निर्दहेदपि सर्वदातिप्रवृद्धोऽसौ रावणो राक्षसाधिपः तस्य तां स्पृशतो गात्रं तपसा न विनाशितं न तदग्निशिखा कुर्यात् संस्पृष्टा पाणिना सती जनकस्यात्मजा कुर्यात् यत्क्रोधकलुषीं कृता जाम्बवत् प्रमुखान् सर्वाननुज्ञाप्य महाहरीन् अस्मिन्नेवं गते कार्ये भवताञ्च निवेदिते नायं सह वैदेह्या द्रष्टुं तौ पार्थिवात्मजौ अहमेकोऽपि पर्याप्तः सराक्षसगणां पुरीं
तां लङ्कां तरसा हन्तुं रावणं च महाबलं किं पुनः सहितो वीरैर्बलवद्विकृतात्मभिः कृतास्तैप्लवगैः शूरैर्भवद्भिर्विजयैषिभिः अहं तु रावणं युद्धे ससैन्यं सपुरःसरं सपुत्रं वदिष्यामि सहोदरयुतं युधि ब्रह्ममैन्द्रं च रौद्रं च वायव्यं वारुणं तथा यदि चक्रजितोऽस्त्राणि दुर्निरीक्षाणि संयुगे तान्यहं विदमिष्यामि निहनिष्यामि राक्षसान् भवतामभ्यनुज्ञातो विक्रमो मे ऋणुद्दितं मया तुला विसृष्टा हि शैलवृष्टिर्निरन्तरा देवानपि रणेन हन्यात् किं पुनः निशाचरान् सागरोऽप्यतियाद्वेलां मन्दरप्रचलेदपि न जाम्बवन्तं समरे कम्पयेदरिवाहिनीं सर्वराक्षससङ्गानां राक्षसा ये च पूर्वकाः अलमेको विनाशाय वीरो वालिसुतः कपिः पनसस्योरुवेगेन नीलस्य च महात्मनः मन्दरोऽपि विशीर्येत किं पुनर्युधि रक्षसाः स देवासुरयक्षेषु गन्धर्वोरगपक्षिषु मन्दैश्च प्रतियोद्धारं शंससद्विविधस्य वा अस्वि पुत्रौ महाभागा वेतौ प्लवगसत्तमौ एतयोपतियोद्धारं न पश्यामि रणाजिरे पितामहवरोस्सेकात् परमं दत्पमास्तितौ अमृतप्रार्थिना वेतौ सर्ववानरसत्तमौ अश्विनोर्माननार्दं हि सर्वलोकपितामहः सर्वावद्यत्वमतुलमनयोर्दत्तवान् पुरा वरोस्सेकेन मत्तौ च प्रमद्य महतीं च मूं सुराणाममृतं वीरौ पीतवन्तौ प्लवङ्गमौ एतावेहविसंक्रुद्धौ सवाजिरथकुञ्जरां लङ्कां नाशयितुं शक्तौ सर्वे तिष्ठन्तु वानराः मयैव निहता लङ्का दग्धा भस्मीकृता पुनः राजमार्गेषु सर्वत्र नाम विश्रावितं मया जयत्यतिबलो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेनाभिपालितः अहं कौशलराजस्य दासः पवनसम्भवः हनुमानिति सर्वत्र नाम विश्रावितं मया अशोकवनिका मध्ये रावणस्य दुरात्मनः अधस्ताच्चिंसुपावृक्षे साध्वी करुणमास्थिता राक्षसेभिः परिवृता शोकसन्तापकर्षिता मेघलेखा परिवृता चन्द्रलेखेव निष्प्रभा अचिन्तयन्ती वैदेही रावणं बलदर्पितं पतिव्रता च शुश्रोणी अवष्टब्दा च जानकी अनुरक्ता हि वैदेही रावं सर्वात्मना शुभा अनन्यचित्ता रामे च पौलोमीव पुरन्दरे तदेकवासः संवीता रजोद्वस्ता तदैव च शोकसन्तापदीनाङ्गी सीता भर्तृहिते रता सा मया राक्षसी मध्ये तच्यमाना मुहुर्मुहुः राक्षसेभिर्विरूपाभिर्दृष्टा हि प्रमदावने वेणीधरा दीना भर्तृचिन्तापरायणा अदस्यं या विवरणाङ्गी पद्मिनीव हिमागमे रावणाद्विनिवृत्तार्धा मर्तव्यकृतनिश्चया कथञ्चिन्मृगशाभाक्षी विश्वासमुपपादिता ततः सम्भाषिता चैव सर्वमर्दं च दर्शिता रामसुग्रीवसङ्ख्यं च श्रुत्वा प्रीतिमुपागता नियतः समुसाचारो भक्तिर्भर्तरिसोत्तमा यन्न हन्ति दशग्रीवं समहात्मा कृतागसं निमित्तमात्रं रामस्तु वदे तस्य भविष्यति सा प्रकृत्यैव तन्वङ्गी तद्वियोगाच्च कर्ष्यताम्
प्रतिपत्पाठशीलस्य विद्येव तनुताङ्गताम् एवमास्ते महाभागा सीता शोकपरायणा यदत्र प्रतिकर्तव्यं तत्सर्वमुपपद्यताम् एवमास्ते महाभागा सीता शोकपरायणा यदत्र प्रतिकर्तव्यं तत्सर्वमुपपद्यताम् इत्यार्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे एकोनषष्टितमः सर्गः आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमन्यत्नमास्ताय दुःखक्षयकरो भव तस्य तद्वचनं श्रुत्वा वालिसूनुरभाषताम् अयक्तं तु विना देवीं दृष्टवद्भिश्च वानराः तस्य तद्वचनं श्रुत्वा वालिसूनुरभाषताम् अयुक्तं तु विना देवीं दृष्टवद्भिश्च वानराः समीपं गन्तुमस्माभिराघवस्य महात्मनः दृष्टा देवी न चानीता इति तत्र निवेदनम् अयुक्तमिव पश्यामि भवद्भिस्ख्यातविक्रमैः न हि न प्लवने कश्चिन्नापि कश्चित् पराक्रमे तुल्यः सामरदैत्येषु लोकेषु हरिसत्तमाः तेष्वेवं हतवीरेषु राक्षसेषु हनुमता किमन्यदत्र कर्तव्यं गृहीत्वा याम जानकीं तमेवं कृतसङ्कल्पं जाम्बवान् हरिसत्तमः उवाच परमप्रीतो वाक्यमर्धवदर्धवितु न तावदेशामतिरक्षमाणो यदा भवान् पश्यति राजपुत्र यदा तु रामस्य मतिर्निविष्टा तदा भवान् पश्यतु कार्यसिद्धिम् न तावदेशामतिरक्षमाणो यदा भवान् पश्यति राजपुत्रः यदा तु रामस्य मतिर्निविष्टा तदा भवान् पश्यतु कार्यसिद्धिम् इत्यार्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे षष्टितमः सर्गः आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमाम् हनुमन्यत्नमास्ताय दुःखक्षयकरो भव ततो जाम्बवतो वाक्यं गृह्णन्त वनौकसः अंगदप्रमुखा वीरा हनुमांश्च महाकपिः प्रीतिमन्तस्ततः सर्वे वायुपुत्रपुरःसराः महेन्द्राद्रिं परित्यज्य प्लवगर्षभाः मेरुमन्दरसङ्काशा मत्ता इव महागजाः चादयन्तैवाकाशं महाकाया महाबलाः सभाज्यमानं भूतैश्च महात्मवन्तं महाबलं हनुमन्तं महावेगं वहन्त इव दृष्टिभिः राघवे चार्धनिर्वृत्तिं कर्तुं च परमं यशः समादाय समुद्धार्ताः कर्मसिद्धिविरुन्नताः प्रियाख्यानोन्मुखाः सर्वे युद्धाभिनन्दिनः सर्वे रामप्रतीकारे निश्चितार्धा मनस्विनः प्लवमानाक्लकमाप्लुत्य ततस्ते काननौकसः नन्दनोपममासेदुर्वनुद्रमं वनन्द्रुमलतायुतं यत्तन्मधुवनं नाम सुग्रीवस्याभिरक्षितम् अदृश्यं सर्वभूतानां सर्वभूतमनोहरं यद्रक्षति महावीर्यः सदा दधिमुखकपिः मातुलकपिमुख्यस्य सुग्रीवस्य महात्मनः ते दद्वनमुपागम्य बभूवुः परमोत्कटाः वानरा वानरेन्द्रस्य मनःकान्ततमं महतु ततस्ते वानरा हृष्टा दृष्ट्वा मधुवनं महतु कुमारमभ्ययाचन्त मधूनि मधुपिङ्गलां ततः कुमारस्तान् वृद्धान् जाम्बवत्प्रमुखान् कपीन्
हनुमान्यददौ तेषां निसर्गं मधुभक्षणे ततश्चानुमता सर्वे सम्प्रहृष्टावनौकसः मुदिता प्रेरिताश्चापि पनृत्यन्तो भवंस्ततः गायन्ति केचित् प्रणमन्ति केचिन् नृत्यन्ति केचित् प्रहसन्ति केचित् पतन्ति केचित् विचरन्ति केचित् प्लवन्ति केचित् प्रलपन्ति केचित् परस्परं केचिदुपाश्रयन्ते परस्परं केचिदुपाक्रमन्ते परस्परं केचिदुपब्रुवन्ते परस्परं केचिदुपारमन्ते ध्रुमाध्रुमं केचिदभिद्रवन्ते क्षतौ नगाग्रान् निपपन्ति केचित् महीतलात् केचिदुदीर्णवेगां महाद्रुमाग्राण्यभि सम्पतन्ति गायन्तमन्यप्रहसन्नुपैति असन्तमन्यत् प्ररुदन्नुपैति रुदन्तमन्यप्रणदन्नुपैति नुदन्तमन्यप्रणुदन्नुपैति नुदन्तमन्यप्रणदन्नुपैति समाकुलं तत्कपि सैन्यमासीन्मधुप्रपाणोत्कटसत्त्वचेष्टम् न चात्र कश्चिन्न बभूव मत्तो न चात्र कश्चिन्न बभूव तृप्तः ततो वनं तैः परिभक्ष्यमाणं द्रुमां च विद्यं सितपत्रपुष्पाणं समीक्षकोपादधिवक्त्रनामा निवारयामास कपिंस्तानं सतैः प्रवृद्धैः परिवस्यमानो वनस्य गोप्ता हरिवीरवृद्धः चकार भूयो मतिमुग्रतेजा वनस्य रक्षां प्रतिवानरेभ्यः उवाच कांचित् परुषाणि दृष्टमसक्तमन्यां च तलैर्जगानां समेत्य कैश्चित् कलहञ्चकार तदैव साम्नोपजगामकाश्चित् सतैर्मदात् सम्परिवाक्यवैक्यैं सतैर्मदा सम्परिवार्यमाख्यैर्बलाच्च तेन प्रतिवार्यमाणैः प्रदर्शितस्त्यक्तभयैः समेत्य प्रहृष्यते चाप्यनवेक्ष्य दोषं न कैस्तुदन्तो दशनैर्दशन्तः तलैश्च पादैश्च समापयन्तः मदात् कपिन्तं कपयः समग्रां महावनं निर्विषयं च चक्रुः न कैस्तुदन्तो दशनैर्दशन्तः तलैश्च पादैश्च समापयन्तः यदात् कपिन्तं कपयः समग्रा महावनं निर्विषयं च चक्रुः इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे 61तमः सर्गः। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमन्यत्नमास्ताय दुःखक्षयकरो भव। तानुवाच हरिश्रेष्ठो हनुमान् वानरर्षभः अव्यग्रमनसो यूयं मधुसेवत वानराः। तानुवाच हरिश्रेष्ठो हनुमान् वानरर्षभः अव्यग्रमनसो यूयं मधुसेवत वानराः। अहमावारयिष्यामि युष्माकं परिपन्थिनः श्रुत्वा हनुमतो वाक्यं हरीणां प्रवरोऽङ्गदः प्रत्युवाच प्रसन्नात्मा पिबन्तु हरयो मधु अवश्यं कृतकारस्य वाक्यं हनुमतो मया अकार्यमपि कर्तव्यं किमङ्गपुनरीदृशम् अङ्गदस्य मुखात् श्रुत्वा वचनं वानरर्षभाः साधु साध्विति संहृष्टा वानरा प्रत्यपूजयन् पूजयित्वां गदं सर्वे वानरा वानरर्षभं जग्मुर्मधुवनं यत्र नदी वेगा इव द्रुतं ते प्रविष्टा मधुवनं पालानाक्रम्य वीर्यतः अतिसर्गाच्च पटवो दृष्ट्वा श्रुत्वा च मैथिलीं पपुः सर्वे मधु तदा रवं रसवत्फलमाददुः उत्पत्य च ततः सर्वे वनपालान् समागतान् ताडयन्ति स्म शतशः सक्तान् मधुवने तदा
मधूनि द्रोणमात्राणि बहुबाहुभिः परिगृह्यते पिबन्ति सहिताः सर्वे निघ्नन्ति स्म तदा परे केचित् पीत्यापविन्द्यन्ति मधूनि मधुपिङ्गलाः मधोच्छिष्टेन केचिश्च जग्नुरन्योन्यमुत्कटाः अपरे वृक्षमूले तु शाकां गृह्य व्यवस्थिताः अत्यद्धञ्च मदग्लानाः पर्णान्यास्तेर्यशेरते उन्मत्तभूता प्लवगा मधुमत्ताश्च हृष्टवतु क्षिपन्ति च तदान्योन्यं स्थलन्ति च तदा परे केचित् क्ष्वेलां प्रकुर्वन्ति केचित् कूजन्ति हृष्टवतु हरयो मधुना मत्ता केचित् सुप्ता महीतले कृत्वा केचिद्दसन्त्यन्ये केचित् कुर्वन्ति चेतरतु कृत्वा केचिद्वदन्त्यन्ये केचिद् बुध्यन्त्यचेतरतु येऽप्यत्र मधुपाला स्युः प्रेष्यादधिमुखस्युतु तेऽपि तैर्वानरैर्भीमैः प्रदिशिद्धादिशो गताः जानुविस्तु प्रकृष्टाश्च देवमार्गञ्च दर्शिताः अब्रुवन् परमोद्विग्ना गत्वा दधिमुखं वचः अनुमता दत्तवरैर्हतं मधुमनं बलातु वयं च जानुविकृष्टा देवमार्गञ्च दर्शिताः ततो दधिमुखक्रुद्धो वनपस्तत्र वानरः अतं मधुवनं श्रुत्वा सान्त्वयामास तान् हरीन् इह गच्छत गच्छामो वानरान् बलदर्पितान् बलेन वारयिष्यामो मधुभक्षयतो वयं श्रुत्वा दधिमुखस्येदं वचनं वानरर्षभाः पुनर्वीरा मधुवनं तेनैव सहसा ययुः मध्ये शैषां दधिमुखः प्रगृह्य तरसा तरुं समभ्यदावद्वेगेन ते च सर्वे प्लवङ्गमाः ते शिलापादपांश्चापि पर्वतांश्चापि वानराः गृहीत्वाभ्यगमन् कृत्वा यत्र ते कपिकुञ्जराः ते स्वामि वचनं वीरा हृदयेष्वसज्जततु त्वरया ह्यभ्यधावन्तः सालतालशिलायुधाः पृष्ठस्तांश्च तलस्तांश्च वानरान् बलदर्पितान् अभ्यक्रामंस्ततो वीराः पालास्तत्र सहस्रशः अददृष्ट्वा दधिमुखं क्रुद्धं वानरपुङ्गवाः अभ्यधावन्तवेगेन हनुमत्प्रमुखास्तदा तं सवृक्षं महाबाहुमापतन्तं महाबलम् आर्यकं प्राहरत्रत्र बाहुभ्यां कुपितोऽङ्गदः मदां दश्च न वेदैनमार्यकोऽयं ममेति सः अदैनं निष्पिपेपेषासु वेगवद्वसुधातले सवग्नबाहुरुभजो विह्वलः सोनितोक्षितः मुमोह सहसा वीरो मुहूर्तं कपिकुञ्जरः ससमास्वस्य सहसा संक्रुद्धो राजमातुलः वानरान् वारयामास दण्डेन मधुमोहितान् स कथञ्चिद्विमुक्तस्तैर्वानरैर्वानरर्षभः उवाचैकान्तमाश्रित्य भृत्यान् स्यान् समुपागतान् एते तिष्ठन्तु गच्छामो बत्तानो यत्र वानरः सुग्रीवो विपुलग्रीवः सह रामेण तिष्ठति सर्वं चैवाङ्गदे दोषं श्रावयिष्यामि पार्थिवे अमर्षि वचनं श्रुत्वा घातयिष्यति वानरान् इष्टं मधुवनं ह्येतः सुग्रीवस्य महात्मनः पितृपैतामहं दिव्यं देवैरपि दुरासदं सवानराणिमान् सर्वान् मधुलुब्धान् गतायुषः घातयिष्यति दण्डेन सुग्रीवः सुहृज्जनान् वदाह्येते दुरात्मानो नृपाज्ञा परिभाविनः
अमर्षप्रभवो रोषः सफलो नो भविष्यति। एवमुक्ता दधिमुखो वनपालान् महाबलः जगाम सहसोत्पत्य वनपालैः समन्वितः। निमेषान्तरमात्रेण स हि प्राप्तो वनालयः सहस्रांशु सुदो धीमान् सुग्रीवो यत्र वानरः रामञ्च लक्षणं चैव दृष्ट्वा सुग्रीवमेव च समप्रतिष्ठां जगतीमाकाशान्निपपातः समप्रतिष्ठां जगतीम् आकाशान्निपपातः सन्निपत्य महावीर्यः सर्वस्तैः परिवारितः हरिर्दधिमुखैः पालैः पालानां परमेश्वरः सदीनवदनो भूत्वा कृत्वा शिरसि चाञ्जलिं सुग्रीवस्य शुभौ मूर्ध्ना शरणौ प्रत्यपीडयतु सदीनवदनो भूत्वा कृत्वा शिरसि चाञ्जलिं सुग्रीवस्य शुभौ मूर्ध्ना शरणौ प्रत्यपीडयत्। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे 62तमः सर्गः। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमाम् अनुमन्यत्नमास्ताय दुःखक्षयकरो भव। ततो मूर्ध्ना निपतितं वानरं वानरर्षभः दृष्ट्वैवोद्विग्नहृदयो वाक्यमेतदुवाच ततुवाचः। ततो मूर्ध्ना निपतितं वानरं वानरर्षभः दृष्ट्वैवोद्विग्नहृदयो वाक्यमेतदुवाचः। ततो मूर्ध्ना निपतितं वानरं वानरर्षभः दृष्ट्वैवोद्विग्नहृदयो वाक्यमेतदुवाचः। उत्तिष्ठोत्तिष्ठ कस्मात् त्वं पादयोः पतितो मम अभयन्ते भवेद्वीर सर्वमेवाभिधीयताम्। स तु विश्वासितस्तेन सुग्रीवेण महात्मना उत्थाय सुमहाप्राज्ञो वाक्यं दधिमुखो ब्रवीत्। नैवर्क्षरजसा राजन्न त्वया नापि वालिनां वनं निसृष्टपूर्वं हि भक्षितं तच्च वानरैः येभिः प्रदर्शिताश्चैव वानरा वनरक्षिभिः मधुन्यचिन्तयित्येमान् न मधुन्यचिन्तयित्येमान् भक्षयन्ति पिबन्ति च शिष्टमत्रापविद्यन्ति भक्षयन्ति तदा परे निवार्यमानास्ते सर्वे भ्रुवौ वै दर्शयन्ति इमे हि संरब्धतरा तत्तदा तैः सम्प्रदर्शिताः वारयन्तो वनात् तस्मा क्रुद्धैर्वानरपुङ्गवैः ततस्तैर्बहुभिर्वीरैर्वानरैर्वानरर्षभां संरक्तनयनैः क्रोधाद्धरय प्रविचालिताः प्राणिभिर्निहता केचिज्जानुभिराहताः प्रकुष्टाश्च यदा कामं देवमार्गं च दर्शिताः एवमेते हताः शूरास्त्वयि तिष्ठति भर्तरीं कृत्स्नं मधुवनं चैव प्रकाशमन्तैः प्रवक्ष्यते। एवं विज्ञाप्यमानन्तं सुग्रीवं वानरर्षभम् अपृच्छत्तं महाप्राज्ञो लक्ष्मणः परवीरः किमयं वानरो राजन्वनपप्रत्युपस्थितः किञ्चार्धमपि निर्दिश्य दुःखितो वाक्यमब्रवीत्। एवमुक्तस्तु सुग्रीवो लक्ष्मणेन महात्मना लक्ष्मणं प्रत्युवाचेदं वाक्यं वाक्यविशारदः आर्यलक्ष्मणसम्प्राह वीरो दधिमुखकपिः अङ्गदप्रमुखैर्वीरैर्भक्षितं मधुवानरैः विचिन्त्य दक्षिणामाशामागतैर्हरिपुङ्गवैः नैषामकृतकृत्यानामीदृशस्याकृदुपक्रमः आगतैश्च प्रमदितं यदा मधुवनं हितैः दर्शितं च वनं कृष्टमुपयुक्तं च वानरैः
वनं यादा विपन्नास्ते साधितं कर्म वानरैः दृष्ट्वा देवी न सन्देहो न चान्येन हनूमता न ह्यन्यः साधनाहेतुः कर्मणोऽस्य हनूमतः कार्यसिद्धिर्मतिश्चैव तस्मिन् वानरपुङ्गवे व्यवसायश्च वीर्यञ्च श्रुतं चापि प्रतिष्ठितं जाम्बवान् यत्र नेता स्यादङ्गदश्च महाबलः हनुमान् चाप्यधिष्ठाता न तस्य गतिरन्यता अङ्गदप्रमुखैर्वीरैर्हतं मधुवनं किल वारयन्तश्च सहितास्तदा जानुभिराहताः एतदर्धमयं प्राप्तो वक्तुं मधुरवागिह नाम्ना दधिमुखो नाम हरिप्रख्यातविक्रमः दृष्टा सीता महाबाहो सौमित्रे पश्य तत्त्वतः अभिगम्य तदा सर्वे पिबन्ति मधुवानराः न चाप्यदृष्ट्वा वैदेहीं विसृता पुरुषर्षभां वनं दत्तवरं वीर्यं दर्शयेयुर्वनौकसः ततः प्रहृष्टो धर्मात्मा लक्ष्मणः सह राघवः श्रुत्वा कर्णसुखावाणीं सुग्रीववचनाच्युतां प्राहृष्यत वृषं रामो लक्ष्मणश्च महाबलः श्रुत्वा दधिमुखस्येदं सुग्रीवस्तु प्रहृष्य च वनपालं पुनर्वाक्यं सुग्रीवप्रत्यभाषत प्रीतोऽस्मि सोऽहं यद्भुक्तं वनं तैः कृतकर्मभिः महर्षितं मर्शनीयं च चेष्टितं कृतकर्मणाम् इच्छामि शीघ्रं हनुमत्प्रदानान् शाकामृगांस्तान्मुगराजदर्पान् द्रष्टुं कृतार्थान् सह राघवाभ्यां श्रोतुं च सीतादिगमे प्रयत्नं प्रीतिः पीताक्षौ सम्प्रहृष्टौ कुमारौ दृष्ट्वा सिद्धार्थौ वानराणां च राजा अङ्गैः संवृष्टैः कर्मसिद्धिं विदित्वा बाह्वोरासन्नां सोतिमात्रन्ननन्दां प्रीतिः पीताक्षौ सम्प्रहृष्टौ कुमारो दृष्ट्वा सिद्धार्थौ वानराणां च राजा अङ्गैः संवृष्टैः कर्मसिद्धिं विदित्वा बाह्वोरासन्नां सोतिमात्रं ननन्दाम् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे 63तमः सर्गः 63तमः सर्गः आपदापहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमन्यत्नमास्ताय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमन्यत्नमास्ताय दुःखक्षयकरो भव सुग्रीवेनैव मुक्तस्तु हृष्टो दधिमुखः राघवं लक्षणं चैव सुग्रीवं चाभ्यवादयतु सप्रणम्य च सुग्रीवं राघवौ च महाबलौ वानरैः सहतैः शूरैः दिवमोवोत्पपातः स यदैवागतः पूर्वं तदैव त्वरितं गतः निपत्य गगनात् भूमौ तद्वनं प्रविवेशः सप्रविष्टो मधुवनं ददर्श हरियूदपान् विमलानुत्थितान् सर्वान् मेहमानान् मधुदकम् सतानुपागमद्वीरो बद्ध्वा करपुटाञ्जलिम् उवाच वचनं श्लक्ष्णमिदं हृष्टवदङ्गदं सौम्यरोषो न कर्तव्यो यदेभिरभिवारितः अज्ञानाद्रक्षविक्रोधाद् भवन्तः प्रतिषेधिताः युवराजस्त्वमीश्यश्च वनस्याश्च महाबलां मौर्क्यात् पूर्वं कृतो दोषस्तं भवान् क्षन्तुमर्हति आख्यातं हि मया गत्वा पितृव्यस्य तवान
पितृव्यस्य तवानघाम् इहोपयातं सर्वेषामेतेषां वनचारिणां सद्वदागमनं श्रुत्वा सहायभिर्हरियूदपैः प्रहृष्टो न तु हृष्टोऽसौ वनं श्रुत्वा प्रदर्शितं प्रहृष्टो मां पितृव्यस्ते सुग्रीवो वानरेश्वरः शीघ्रं प्रेषय सर्वांस्तानिति होवाच पार्थिवः श्रुत्वा दधिमुखस्तैतद्वचनं श्लक्ष्णमदङ्गं वचनं श्लक्ष्णमयं मङ्गदं वचनं श्लक्ष्णमङ्गदः अब्रवीत्तान् हरिश्रेष्ठो वाक्यं वाक्यविशारदः शङ्के श्रुतोऽयं वृत्तान्तो रामेण हरियूदपाः तत्क्षमं नेहनस्तातुं कृते कार्ये परन्तपाः पीत्वा मधु यदा कामं विश्रान्ता वनचारिणः किं शेषं गमनं तत्र सुग्रीवो यत्र मे गुरुः सर्वे यदा मां वक्ष्यन्ति समेत्य हरियूदपाः तदास्मि कर्ता कर्तव्ये भवद्भिः परवानहम् नाज्ञापयितुं मीशोऽहं युवराजोऽस्मि यद्यपि अयुक्तं कृतकर्माणो यूयं दर्शयितुं मया ब्रुवतश्चाङ्गदस्वैवं श्रुत्वा वचनमव्ययं प्रहृष्टमनसो वाक्यमिदमूचुर्मनौकसः एवं वक्ष्यति को राजन् प्रभुः सन् वानरर्षभा ऐश्वर्यमदमत्तो हि सर्वोऽहमिति मन्यते तदचेदन्तु सदृशं वाक्यं नान्यस्य कस्यचित् सन्नतिर्हितवाक्याति भविष्यत् शुभयोग्यताम् सर्वे वयमपि प्राप्ता तत्र गन्तुं कृतक्षणाः सतत हरिवीराणां सुग्रीवप्रतिरव्ययः त्वया ह्यनुक्तैर्हरिभिर्नैव शक्यं तदात्पदम् क्वचिद्गन्तुं हरिश्रेष्ठभ्रूमः सत्यमिदं तु ते एवं तु वदतां तेषामङ्गदप्रत्यभाषताम् भाडं गच्छामयुत्युक्त्वा उत्पपातमहीतलात् उत्पतन्तः मनून्पेतुः सर्वे ते हरियूदपाः कृत्वा काशन्निराकाशं यत्रोत्क्षिप्ता इवाचलाः ते मरं सहसोत्पत्य वेगवन्तप्लवङ्गमाः विनदन्तो महानादं घनावातेरिता यथा अङ्गदे समनुप्राप्ते सुग्रीवो वानराधिपः उवाच शोकोपहतं रामं कमललोचनं समास्वसहि भद्रन्ते दृष्टा देवी न संशयः नागन्तुमिव शक्यन्तैरतीते समये हिनः नमत्सकाशमागच्छेत् कृत्ये हि विनिपातिते युवराजो महाबाहुः प्लवतां प्रवरोऽङ्गदः यद्यप्यकृतकृत्यानामीदृशस्यादुपक्रमः भवेत् स दीनवदनो भ्रान्तविप्लुतमानसः पितृपैतामहं चैतत्पूर्वकैरभिरक्षितं न मे मधुवनं अन्यादं पृष्ठप्लवगेश्वरः कौसल्या सुप्रजा समास्वसिः सुव्रतां दृष्ट्वा देवी न सन्देहो न चान्येन हनुमता न ह्यन्यः कर्मणो हेतुः साधनेस्य हनुमतः अनुमतिः सिद्धिश्च मतिश्च मतिसत्तमा व्यवसायश्च वीर्यञ्च सूर्ये तेज इव ध्रुवं जाम्बवान् यत्र नेता स्यादङ्गदश्च बलेश्वरः हनुमान् चाप्यधिष्ठाता न तस्य गतिरन्यथा मा भोश्चिन्ता समायुक्तः सम्प्रत्यमितविक्रमां ततः किल शब्दं शुश्रावासन्नमम्बरे अनुमत्कर्मदुष्टानां नर्दतां काननौकसाम् किष्किन्धामुपयातानां सिद्धिं कथयतामिव ततः श्रुत्वा निनादन्तं कपीनां कपिसत्तमः
आयताञ्चितलाङ्गूलः सोऽभवद्दृष्टमानसः आजग्मुस्तेऽपि हरयो रामदर्शिनकाङ्क्षिणः अङ्गदं पुरतः कृत्वा हनूमन्तं च वानरं तेऽङ्गदप्रमुखा वीरा प्रहृष्टाश्च मुदान्विताः निपेतुर्हरिराजस्य समीपे राघवस्य च हनुमांश्च महाबाहुः प्रणम्य शिरसा ततः नियतामक्षतां देवीं राघवायन्यवेदयत् निश्चितार्धस्ततस्तस्मिन् सुग्रीवपवनात्मजे लक्ष्मणप्रीतिमान् प्रीतं बहुमानादवैक्षत प्रीत्या च रममानोद राघवः परवीरः बहुमानेन महता हनुमन्तमवैक्षत प्रीत्या च रममानोद राघवः परवीरः बहुमानेन महता हनुमन्तमवैक्षत इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे 64तमः सर्गः आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमां हनुमन्यत्तमास्ताय दुःखक्षयकरो भव ततः प्रस्रवणं शैलं ते गत्वा चित्रकाननं प्रणम्य शिरसा रामं लक्ष्मणं च महाबलं ततः प्रस्रवणं शैलं ते गत्वा चित्रकाननं प्रणम्य शिरसा रामं लक्ष्मणं च महाबलं युवराजं पुरस्कृत्य सुग्रीवमभिवाद्य च प्रवृत्तिमदसीताया प्रवक्तुमुपचक्रमुः रावणान्तःपुरे रोदं राक्षसीभिश्च तज्जनं रामे समनुग्रागञ्च यच्चायं समयकृतः एतदाख्यान्ति ते सर्वे हरयो रामसन्निधौ वैदेहीमक्षतां श्रुत्वा स्तोत्तरमब्रवीत् क्व सीता वर्तते देवी कथञ्च मयि वर्तते एतन्मे सर्वमाख्यातवैदेहीं प्रतिवानराः रामस्य गदितं श्रुत्वा हरयो रामसन्निधौ सोदयन्ति हनुमन्तं सीतावृत्तान्तकोविदं श्रुत्वा तु वचनं तेषां हनुमान् मारुतात्मजः प्रणम्य शिरसा देव्यै सीतायै तां दिशं प्रति उवाच वाक्यं वाक्यज्ञः सीताया दर्शनं यदा समुद्रं लङ्घयित्वाहं शतयोजनमायतम् अगच्छं जानकीं सीतां मार्गमानो दिदृक्षया तत्र लङ्केति नगरी रावणस्य दुरात्मनः दक्षिणस्य समुद्रस्य तीरे वसति दक्षिणे तत्र दृष्टा मया सीता रावणान्तःपुरे सती सन्यस्य त्वयि जीवन्ति राममनोरथं दृष्टा मे राक्षसी मध्ये तज्यमाना मुहुर्मुहुः राक्षसीभिर्विरूपाभिरक्षिता प्रमदावने दुःखमापद्यते देवी तवा दुःखोचिता सती रावणान्तःपुरे रुद्धा राक्षसीभिः सुरक्षिता एकवेणीधरा दीना त्वयि चिन्तापरायणाम् अधस्यैया विवर्णाङ्गी पद्मिनीव हिमागमे रावणाद्विनिवृत्तार्धा मर्तव्यकृतनिश्चया देवी कथञ्चित् मनामार्गिता मया इक्ष्वाकुवंश विख्यातिं शनैः कीर्तयतानघां सा मया नरशार्दूलविश्वासमुपपादितां ततः सम्भाषिता देवी सर्वमर्दं च दर्शिता रामसुग्रीवसख्यं च श्रुत्वा प्रीतिमुपागता नियतः समुदाचारो भक्तिश्चास्यास्तदा त्वयि एवं माया महाभागा दृष्टा जनकनन्दिनीम् उग्रेण तपसा युक्ता त्वद्भक्त्या पुरुषर्षभां
अविज्ञानं च मे दत्तं यदा वृत्तं तवान्तिके चित्रकूटे महाप्राज्ञवायसं प्रति राघव विज्ञाप्यश्च नरव्याघ्रो रामो वायसुतत्वया अखिलेनेह यदृष्टमिति मामाह जानकी अयं चास्मै प्रदातव्यो यत्नात् सुपरिकक्षितः ब्रुवता वचनान्वेवं सुग्रीवस्योपसृण्वतः एष शोडामणिः श्रीमान्मया सुपरिरक्षितः मनःशिलायास्तिलको गण्डपार्श्वे निवेशितः त्वया प्रणष्टे तिलके तङ्किल स्मर्तुमर्हसि एष निर्यातितः श्रीमान्मया तावारिसम्भवः एतं दृष्ट्वा प्रमोदिष्ये व्यसने त्वामिवानघ जीवितं धारयिष्यामि मासं दशरथात्मजा ऊर्ध्वं मासान्न जीवेयं रक्षसां वशमागता इति मामब्रवीत् सीता कृशाङ्गी वरवर्णिनी रावणान्तःपुरे रुद्धा मृगीवोत्पुल्ललोचना एव देवमया ख्यातं सर्वराघवयध्यतां सर्वदा सागरजले सन्तारप्रविधीयतां तौ जाता स्वासौ राजपुत्रौ विदित्वा तच्चाविज्ञानं राघवाय प्रदाय देव्या चाख्यातं सर्वमेवानुपूर्व्याद् वाचा सम्पूर्णं वायुपुत्रः सशंसः तौ जाता स्वासौ राजपुत्रौ विदित्वा तच्चाविज्ञां राघवाय प्रदाय देव्या चाख्यातं सर्वमेवानुपूर्व्याद् वाचा सम्पूर्णं वायुपुत्रं शशंसा इत्यार्षे वाल्मीकीये श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे 65तमः सर्गः। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमाम् हनुमन्यत्नमास्ताय दुःखक्षयकरो भव। एवमुक्तो हनुमता रामो दशरथात्मजः तं मणिं हृदये कृत्वा प्ररुरोदस लक्ष्मणः तं तु दृष्ट्वा मणिश्रेष्ठं राघवः शोककर्षितः नेत्राभ्यामश्रुपूर्णाभ्यां सुग्रीवमिदमब्रवीत् यथैव धेनुस्रवति स्नेहाद्वत्सस्य वत्सलाम् तदा ममापि हृदयं मणिरत्नस्य दर्शनात् मणिरत्नमिदं दत्तं वैदेह्या ससुरेण मे वधूकाले यदा बद्धमधिकं मूर्ध्निशोभते अयं हि जलसङ्भूतो मणिः सज्जनपूजितः यज्ञे परमतुष्टेन दत्तः शिक्रेण धीमता इमं दृष्ट्वा मणिश्रेष्ठं यदा तातस्य दर्शनम् अद्यास्म्यवगतः सौम्य वैदेहस्य तदा विभोः अयं हि शोभते तस्या प्रियाया मूर्ध्नि मे मणिः अस्याद्य दर्शनेनाहं प्राप्तान्तामिव चिन्तये किमाह सीता वैदेही ब्रूहि सौम्य पुनः पुनः पिता स्मृतो येन सिञ्चन्ति वाक्यवारिणाम् इतस्तु किं दुःखतरं यदिमं वारिसम्भवं मणिं पश्यामि सौमित्रे वैदेहीमागतं विनां चिरञ्जीवति वैदेही यदि मासं धरिष्यति न जीवेयं क्षणमपि विना तामसि ते क्षणां नय मामपि तन्देशं यत्र दृष्टा मम प्रिया न तिष्ठेयं क्षणमपि प्रवृत्तिमुपलभ्य च न तिष्ठेयं क्षणमपि प्रवृत्तिमुपलभ्य च कथं सा मनुशुश्रोणि भीरुभीरुः सती सदा भवायहानां घोराणां मध्ये तिष्ठति रक्षसां शारदस्तिमिरोन्मुक्तो नूनं चन्द्र इवाम्बुधैः आवृतं वदनं तस्या न विराजति राक्षसैः किमाह सीता हनुमं तत्त्वतः कदयाद्यमे एतेन खलु जीविष्ये भेषजेनातुरो यथा
मधुरा मधुरालापा किमाहमवामिनीं मद्विहीना वरारोहा हनुमन् कथयस्व मे मधुरा मधुरालापा किमाहमम भामिनीं मद्विहीना वरारोहा हनुमन् कथयस्व मे। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे षट्षष्टितमः सर्गः। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमां हनुमन्यत्नमास्ताय दुःखक्षयकरो भव। एवमुक्तस्तु हनुमान् राघवेन महात्मना सीताया भाषितं सर्वं न्यवेदयत राघवे। एवमुक्तस्तु हनुमान् राघवेन महात्मना सीताया भाषितं सर्वं न्यवेदयत राघवे। इदमुक्तवती देवी जानकी पुरुषर्षभा पूर्ववृत्तमविज्ञानं चित्रकूटे यदा तदं सुखसुप्ता त्वया सार्धं जानकी पूर्वमुत्थिता वायसः सहसोत्पत्त्य विदधारस्तनान्तरे पुर्यायेन सुप्तस्तं देव्यङ्के भरताग्रजां पुनश्च किल पक्षीश देव्या जनयति व्यथां पुनः पुनरुपागम्य विरराधवृशङ्किलां ततस्त्वं बोधितस्तस्याः सोनितेन समुक्षितः वायुसेन स तेनैव सततं बाध्यमानया बोधितः किल देव्या त्वं सुखसुप्तः परन्तपां तां तु दृष्ट्वा महाबाहो दारितां च स्तनान्तरे आशीविषयव क्रुद्धो निःश्वसन्नभ्यभाषदां नगाग्रैक्येन ते भीरुदारितं तु स्तनान्तरं क्रीडति सरोषेण पञ्चवक्त्रेण भोगिनां निरीक्षमाणः सहसा वायसं समवैक्षताः नखैः सरुधिरैस्तीक्ष्णैस्तामेवाभिमुखस्थितम् सुतः किल सचक्रस्य वायसः पततां वरः ददान्तरशरशीघ्रं पवनस्य गतौ समः ततस्तस्मिन्महाबाहो कोपसंवर्तिते क्षणः वायुसे त्वं कृदा क्रूरां मतिमतां वरां सदर्पं संस्तराद्गृह्य ब्रह्मास्त्रेण ह्ययोजयः सदीप्तयव कालग्निर्जह्वालाभिमुखं गगम् क्षिप्तवास्त्वं प्रदीप्तं हि दर्पन्तं वायसं प्रति ततस्तु वायसं दीप्तः सन्दर्भोऽनुजगामः सपित्रा च परित्यक्तः सुरैश्च समहर्षिभिः त्रीन् लोकान् सम्परिक्रम्य त्रातारन्नादिगच्छति पुनरेवागतस्तत्तस्त्वत्सखा च मरिन्दमां सतन्निपतितं भूमौ शरण्यः शरणागतं वदार्हमपि काकुत्स कृपया पर्यपालयः मोघमस्त्रन्न शक्यं तु कट्यमित्येव राघवां भवांस्तस्याक्षिकाकस्य हिनस्मिस्तस दक्षिणं रामत्वां स नमस्कृत्य राज्ञे दशरथाय च विसृष्टस्तु तदा काहः प्रतिपेदे सुमालयम् एवमस्त्रमिदां श्रेष्ठः सत्तवान् शीलवानपि किमर्धमस्त्रं रक्षस्सु न योजयति राघवः न नागानापि गन्धर्वा नासुरा न मरुद्गणाः न च सर्वे रणे शक्ता रामं प्रति समासितुं तस्य वीर्यवदः कश्चिद्यद्यस्ति मयि सम्भ्रमः किं क्षिप्रं सुनिशितैर्बाणैर्हन्यतां युधि रावणः भ्रातुरादेशमाज्ञाय लक्ष्मणो वा परन्तपः स किमर्धं नरवरो न मां रक्षति राघवः शक्तौ तौ पुरुषौ व्याघ्रौ वाव्यग्निसमतेजसौ सुराणामपि दुर्धर्षौ किमर्धं मामुपेक्षतः मवैव दुष्कृतं किञ्चिन्महदस्ति न संशयः समर्थावपि
समर्थावपि तौ यन्मान्नावेक्षेते परन्तपौ वैदेह्यावचनं श्रुत्वा करुणं साश्रुभाषितं पुनरप्यहमार्यां तामिदं वचनमब्रुवम् त्वच्चोकविमुखो रामो देवी सत्येन ते शपे रामे दुःखाभिभूते तु रक्षणपरितप्यते कथञ्चिद्भवति दृष्टानकालपरिशोषितुम् इमं मुहूर्तं दुःखानामन्तं रक्षसि भामिनी तावौ नरशार्दूलौ राजपुत्रावनिन्दितौ तद्दर्शनकृतोत्साहौ लङ्कां भस्मीकरिष्यतः अत्वा च समरे रौद्रं रावणं सह बान्धवं राघवस्त्वां वरारोहे स्वां पुरीं नयते ध्रुवं यत्तु रामो विजानीयादविज्ञानमनिन्दिते प्रीतिसंजननं तस्य प्रदात्वन्तुमिहार्हसि सा विवीक्षति सर्वा वेण्युद्घ्रदनमुत्तमं मुक्त्वा वस्त्रा ददौ मह्यं मणिवेतं महाबला प्रतिगुह्यमणिं दिव्यं तव हेतोरघूद्वः शिरसा तां प्रणम्यार्यामहमागमने त्वरे गमने च कृतोत्साहमवेक्ष वरवर्णिनीं विवर्धमानं च हि मामुवाच जन्मकात्मजां वां विवर्धमानं च हि मामुवाच जनकात्मजाम् अश्रुपूर्णमुखी दीना बाष्पसंदिग्धभाषिणी मोत्पतनसम्भ्रान्ता शोकवेगसमाहता हनुमन् सिंहसङ्कासौ तावौ रामलक्ष्मणौ सुग्रीवं च सहामात्यं सर्वान् ब्रूयाह्यनामयम् यदा च स महाबाहुर्मान्तारयति राघवः अस्माद्दुःखाम्बुसंरोधात् त्वं समादातुमर्हसि इमं च तीव्रं मम शोकवेगं रक्षोभिरेभिः परिवस्यनं च ब्रूयास्तु रामस्य गतः समीपं शिवश्च ते द्वास्तु हरिप्रवीर एतत्तवार्या नृपराजसिंहसीतावच प्राह विषादपूर्वम् एतच्च बुद्ध्वा गदितं मया त्वं श्रद्धस्व सीतां कुशलां समग्राम् एतत्तवार्या नृपराजसिंहसीतावच प्राह विषादपूर्वम् एतच्च बुद्ध्वा गदितं मया त्वं श्रद्धस्व सीतां कुशलां समग्राम् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे 67तमः सर्गः। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमां हनुमन्यत्नमास्ताय दुःखक्षयकरो भव। एवमेतत्पुरावृत्तम् आख्यानं भद्रमस्तु वः प्रव्याहरत विस्रब्धं बलं विष्णो प्रवर्धतां लाभस्तेषां जयस्तेषां कुतस्तेषां पराभवः येषामिन्दीवरस्यामो हृदये सुप्रतिष्ठितः काले वर्षतु पर्जन्यपृथिवी सस्यशालिनी देशोऽयं क्षोभरहितो ब्राह्मणाः सन्तु निर्भयाः कावेरी वर्धतां काले काले वर्षतु वासवः श्रीरङ्गनाथो जयतु श्रीरङ्गश्रीश्च वर्धतां स्वस्ति प्रजाभयपरिपालयन्तां न्याय्येन मार्गेण महीं महिषाः गोब्राह्मणेभ्यः सुमस्तु नित्यं लोकाः समस्ताः सुखिनो भवन्तु मङ्गलं कौशलेन्द्राय महनीयगुणाब्धये चक्रवर्तितनूजाय सार्वभौमाय मङ्गलं वेदवेदान्तवेद्याय मेघश्यामलमूर्तये पुंसां मोहनरूपाय पुण्यश्लोकाय मङ्गलं विश्वामित्राङ्गरङ्गाय मिथिलानगरीपतेः भाग्यानां परिपाकाय भव्यरूपाय मङ्गलं
पितृभक्ताय सततं भ्रातृभिः सह सीतया नन्दिताखिललोकाय रामभद्राय मङ्गलं त्यक्षसाकेतवासाय चित्रकूटविहारिणे सेव्याय सर्वयमिनां धीरोधाराय मङ्गलं सौमित्रिणा च जानक्या चापभानाशिधारिणे संसेव्याय सदा भक्त्या स्वामिने मम मङ्गलं दण्डकारण्यवासाय खण्डितामरशत्रवे रुद्रराजाय भक्ताय मुक्तिदायास्तु मङ्गलं सादरं शबरी दत्तफलमूलाभिलाषिणी सौलभ्यपरिपूर्णाय सक्तोद्रिक्ताय मङ्गलं हनुमत्समवेताय हरिशाभीष्टदायिने वालिप्रदमनायास्तु महाधीराय मङ्गलं श्रीमते रघुवीराय सेतोल्लङ्घितसिन्धवे जितराक्षसराजाय रणधीराय मङ्गलम् आसाद्य नगरीं दिव्यामभिषिक्ताय सीतया राजाधिराजराजाय रामभद्राय मङ्गलं मङ्गलाशासनपरैर्मदाचार्यपुरोगमैः सर्वैश्च पूर्वैराचार्यैः सत्कृतायास्तु मङ्गलम् यदक्षरपदभ्रष्टं मात्राहीनं च यद्भवेत् तत्सर्वं क्षम्यतां देवनारायण नमोऽस्तु ते विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्व पुरुषोत्तमः कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यः सकलं परस्मै नारायणायेति समर्पयामि श्रीमन्नारायणायेति समर्पयामि श्रीरघुनन्दन परब्रह्मणे नमः। ॐ शान्तिः शान्तिः शान्तिः।